పంచభూత క్రియ శివుడిలోని భూతేశ్వరుడు అనే అంశాన్ని ఆవాహన చేస్తుంది. समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। आचमनीयं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। पुष्पाञ्जलि। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्मा तस्मै श्री गुरवे नमः। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। श्रीब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं विश्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यम् एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्री गुरवे नमः। पुष्पाञ्जलिं समर्पयामि श्रीगुरुचरणकमलेभ्यो नमः। संसारसमुद्रताय नौकायिताभ्यां गुरुभक्तिताभ्यां वैराग्यसाम्राज्यतत्पूजनाभ्यां नमो नमः। श्रीगुरुपादुकाभ्यां कवित्ववाराशिसागराभ्यां दौर्भाग्यदावाम्बुधमालिकाभ्यां दूरीकृतानं रविपद्धतेभ्यां नमो नमः। श्रीगुरुपादुकाभ्यां
सर्वविदाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां स्वाचापराणामखिलेष्टताभ्यां स्वाहा सहाय चतुरन्दराभ्यां स्वान्ता च भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्यां कामादिसर्प